उन्नमन्न भारतस्याद्य भाग्योदये नव्यभव्याकृतिर्गीयमानोन्नतिः चित्रचक्राङ्कितो राज्यमुद्राञ्चितो धूयतां धूयतां जन्मभूमिर्ध्वजः दास्यतामिस्त्रमुक्ताधुना जन्मभू स्वाधिकारप्रभा वासमाना समा हन्तरुष्यन्ति गायन्ति सन्तोऽधुना जन्मभूमिध्वजो धूयतां धूयताम् उन्मदैः शासकैः पादघातैश्चिरं बोधितः कुपितो देशकण्ठीरवः जृम्भते धीरगम्भीरनादैरसो वन्द्यतां वन्द्यतामेष देशध्वजः यस्त्रिभिर्विश्वमूलैर्गुणैरञ्जितो विष्णुना किन्तु चक्रेण संरक्षितः भारतीयैर्वृषं पूतये भावितो भ्राजतां भ्राजतां भारतीयो ध्वजः लोकमान्यादिभिर्माननीयाशयैर्लोकमान्यः कृतः कोकबन्धुप्रभा विश्वमान्योऽधुना भव्यभावालयः स्तूयतां स्तूयतां राष्ट्रमौलिध्वजः आहि माद्रिरथा प्यासमुद्राचिरं पूर्ववङ्गादिगान्धारदेशावधि स्थापितो मानितो नन्दितो वन्दितो वन्द्यतां वन्द्यतां जन्मभूमिध्वजः वन्द्यतां वन्द्यतां जन्मभूमिध्वजः वन्द्यतां